अथ अष्टसप्ततितमोऽध्यायः। मूलनक्षत्रम् तृतीयचरणम्। शिव उवाच। सरव्याचोत्तरकूले मङ्गलं नाम वै पुरम्। तत्र क्षत्री वसत्येको मद्यं मांसं भुनक्ति सः। भावसेनश्च नाम्ना स तस्य पत्नी मनोहरा। वेश्याद्युतरतश्चासौ लुब्धचोरेषु सम्मतः। प्रत्यहं चौरकर्मेण व्ययं कुर्यादिने दिने। ततो बहुगते काले तस्य मृत्युरभूत् किल। सर्पेणापि महादेवी यमदूतैर्यमाज्ञया। रौरवे नरके क्षिप्तः 60 वर्षसहस्रकम्। नरकान्निर्गतो देवी व्याघ्रयोनिं ततो लभत। मानुषत्वं ततो लेभे कुले महति पूजिते। पूर्वजन्मनि भो देवी दीपदानं कृतं यतः। तत्फलेन महादेवी धनाढ्यत्वं प्रजायते। मद्यपानफला देवी बेलाज्वरसमुद्भवः। वेश्यासुरतसंयुक्तो यतोऽसौ पूर्वजन्मनि। तेन पापेन भो देवी पुत्राणां मरणं खलु। मनस्युद्वेगतां नित्यं जातो द्यूतरतः पुरा। अस्य शान्तिं प्रवक्ष्यामि सर्वपापविशुद्धये। गृहवित्तषडंशेन पुण्यकार्यं च कारयेत्। वापीकूपतडागांश्च पथि मध्ये च कारयेत्। गायत्रीमूलमन्त्रेण लक्ष्यं जाप्यं वरानने। दशांशहवने तद्वत् तर्पणं मार्जनं तथा। दशवर्णा ततो दद्यात् वृषभेन समन्विताम्। एवं पापविशुद्धिः स्यात् नात्र कार्या विचारणा। पुत्रश्च जायते देवी वन्ध्यात्वं च प्रणश्यति। मृतवत्सा लभेत् पुत्रं चिरञ्जीविनमुत्तमम्। रोगा विनाशमायान्ति व्याधयश्च तथा शिवे। इति अष्टसप्ततितमोऽध्यायः।